मित्राणि केशांचन विचाराणां सम्यक्तया अवगमने मया अनेकानि वर्षाणि यापितानि किन्तु अहम् अधुना एकेन निमेषेण तत्वदामि आम् जीवनस्य दश तिक्तसत्यानि भवताम् इष्टं कार्यम् आरब्धुं योग्यः कालः आगच्छतु इति यदि प्रतीक्षन्ते तर्हि भवताम् संपूर्णं जीवनं व्यर्थं भवति अन्ततो गत्वा तत् कार्यं कर्तुं न शक्नुवन्ति एव वेतनं मादकवस्तु इव भवन्तः भवताम् स्वप्नान् विस्मरेयुः इति कारणतः भवताम् यजमानः भवद्भ्यः वेतनं ददाति भवताम् आत्मीयमित्रेषु आत्मीयबान्धवेषु च यावन्वा विश्वासः भवतु भवतां रहस्यानि तेषां पुरतः न प्रकटयन्तु अन्यनिन्दां त्यक्त्वा सर्वान् क्षमन्ते चेत् दशगुणितं सन्तोषम् आप्नुं शक्नुवन्ति भवन्तः जानन्ति वा भवन्तः जीवनस्तरं यदा वर्धयन्ति इत्युक्ते अप्ग्रेड् भवन्ति तदा भवतां 99% मित्राणि दूरे भवन्ति शतशः पुस्तकानां पठनस्य अपेक्षया भवत्सु अनुशासनं कार्याणां कार्यपथे आनयनप्रवृत्तिः च बहु प्रभावयुता भवति यदि भवन्तः सर्वान् विचारान् वैयक्तिकरूपेण न परिगणयन्ति चेत् भवतां प्रबुद्धता वर्धते यदा भवतां वयः 30 भवति तदा धनसम्पादनस्य शरीरपरिरक्षणायाः कुटुम्बनिर्वहणस्य च सामर्थ्यं प्राप्तवन्तः भवेयुः एकाकिना भवितव्यम् इति विचिन्त्य दुष्टजनानां सहवासं जनाः कुर्वन्ति सर्वादौ तद्भयं त्यजन्तु